नमः। हरिः श्रीमात्रे नमः। ॐ दकुष्ट्राभ्यां नलें लोञ्जां ह्यैस्तस्कराव उत हर्व्याकुस्तेनान्भागावस्तांस्तवङ्खा तसुखादितान्नो अतुलितबलधामं हेमशैलापदेहम् सकलगुणनिधानम् ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशम् रघुपतिप्रियभक्तम् वातजातन्नमामि नीलाञ्जनम् समाभासम् रविपुत्रम् यमाग्रजम् छायामारतण्डसम्भूतम् तन्नमामि शनेश्चरम् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातः पूजनार्थे गन्धाक्षुतपुष्पैः सम्पूज्य अथ धूपः वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपं ग्रापयामि साच्चञ्जवरसंयुक्तं वह्निनां योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापः दीपं दर्शयामि धूपदीपान्ते उपहारनैवेद्यं निवेदयामि चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रन्निधाय गायत्रीमन्त्रेण पात्रान् सम्प्रोक्ष्य धेनवाः अमृते हृदय सत्यन्वरतेन परिषिञ्जामि। ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय